पयोद्व्यन्तरिक्षे पयोधाः पयश्वतिः प्रदिशः शन्तो मह्यम् कामधेनुः समुद्भूतम् सर्वेषाम् जीवनम् परम् पावनयज्ञहेतुश्च पयःस्नानम् प्रतिगृह्यताम्। भगवते श्री शाम सदाशिवाय नमः। श्री कोटेश्वर महादेव श्रीय नमो। उमा गौरी दिव्ये नमो नमः। पयःस्नानम् समर्पयामि। श्री शाम सदाशिवाय नमः। पयःस्नानम् समर्पयामि। जपदग्नेः कस्य औषद्रायकम् मद्देवे कुद्रयाय मन्तन्नो अस्तु त्रियायुगम्। श्री शाम सदाशिव श्री गुणेश महापादकेधरटभगो सहजराक्षसदेवदर्शनिल्यानामकाशभवनहात्मना भवानवस्थायिधायानतदृढवे भाव्यामुत्तते नभो भाव्यान्तवधन्वनेमानवहन्तवधमानवकर्मार्थाञ्जलिदन्तर्पयन्ति पद्मेशताम्बरणाम् तामियो भवेक्षिरम् चन्द्राप्रभाषम् यशिताचरिन्तीम् श्रीमुलकेतेक्षमुदारम् तामद्विनुशरणम् प्रपद्ये लक्ष्मीलक्षताम् ताम्बरणयादिवर्णे तप्स्वति जातवनस्पति दोक्षोदमिरोदस्सफलाञ्जसारोदन्तयान्तरश वैयालक्ष्मीमहेश्वराय नमः। शिवाय श्रीमतराय च श्रीखंडरम चंदनम दिव्यम शादत स्वाहा बाशो अग्ने विश्वारो पग्गो नमः शिवाय। हरे हरे बोले नमः शिवाय।